ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र षोडशः पाठः गतपाठः प्रवृत्तः। तस्मिन् षोडशे पाठे वयं मुखनासिकावचनोनुनासिकः इति सूत्रं पठितवन्तः। तत्र मुखनासिकावचनः इत्यस्मिन् पदे समासविचारः, कथं तस्य विग्रहः भवति, कः समासः तत्र आश्रीयते इति विचारः सूक्ष्मतया तत्र कृतः। वचनशब्दस्य कः अर्थः तदपि अस्माभिः दृष्टम्। अपि च ज्ञातं यत् यः स्वरः अथवा यः वर्णः, यः वचनः मुखेन अपि च नासिकया युगपत् द्वयोः प्रयोगेण उच्चार्यते, सः वर्णः अनुनासिकः भवति इत्यर्थः। तत्र एतम् अनुनासिकं स्वीकृत्य एव कस्यचित् स्वरस्य 18 भेदाः भवन्ति। तेषां स्वराणाम् 18 भेदानां परिगणनम् अपि अस्माभिः गतपाठे एव कृतं। नाम अ इ उ ऋ एते वर्णाः 18 प्रकारकाः भवन्ति, नाम 18 प्रकाराः एतेषां भवन्ति इत्यर्थः। लृवर्णस्य 12, तस्य 18 न भवन्ति, 12 एव भवन्ति। कुतः? तस्य दीर्घः भेदः न भवति इति कृत्वा। दीर्घः यदि न्यूनः तर्हि साक्षात् तत्र 6 भेदाः ततः न्यूनाः भवन्ति। उदात्त अनुदात्तस्वरिताः अनुनासिकपक्षीयाः, उदात्त अनुदात्तस्वरिताः निरनुनासिकपक्षीयाः दीर्घभेदस्य न्यूनाः भवन्ति इति कृत्वा तस्य 12 एव भेदाः भवन्ति इति अस्माभिः पठितं। ततः परम् एचः ये वर्तन्ते, ए ऐ ओ औ, तेषामपि 12 एव भेदाः भवन्ति। कुतः? यतः एचां ह्रस्वः न भवति इति कृत्वा। समीचीनम् इति एतावान् विषयः अस्माभिः पठितः गतदिवसे इति। इदानीम् अग्रे अस्माभिः अग्रिमं सूत्रम् अत्र पठनीयं वर्तते। तस्य सूत्रस्य अवतरणिकायां व्याख्याता किमपि कथयन्नस्ति, तद्वचनम् अस्माभिः तत्र आदौ पठनीयम्। एवञ्च संज्ञाप्रकरणस्य अस्य 17 एषः पाठः अपि आरब्धः भवति। अस्तु, किमुच्यते पश्यन्तु। अथ अणुदित्सवर्णस्य चाप्रत्ययः इति एकं सूत्रम् अस्माभिः अचिरेण एव अस्मिन् एव प्रकरणे, संज्ञाप्रकरणे एव पठिष्यते। अष्टाध्याय्याः प्रथमपादस्थं तत्सूत्रं भवति, अग्रे पठिष्यते। अणुदित्सवर्णस्य चाप्रत्ययः इति अ इ उ इत्यादि संज्ञां वक्ष्यन् सवर्णसंज्ञामाह इति। भवन्तः चिन्तयेयुः एतां पङ्क्तिं पठित्वा, भोः अ इत्यपि काचित् संज्ञा भवति वा? अथवा इ अथवा उ ऋ लृ ए ओ ऐ औ इमाः अपि काश्चन संज्ञाः भवन्ति वा? इत्येतत् सत्यं भवन्ति। तत् अणुदित्सवर्णस्य इत्यत्र एव गत्वा विस्तरेण ज्ञास्यते, परन्तु प्रकृते तु अहं सूक्ष्मतया अत्र वदामि। अणुदितसवर्णस्य चाप्रत्ययः इति सूत्रं तत्र ग्रहणकशास्त्रम् इति नाम्ना पाणिन्यष्टके
प्रसिद्धं किं ग्रहणकशास्त्रम् अर्थात् अणुदितसूत्रं तं वर्णं तथा समर्थं करोति यत् सः वर्णः स्वस्य यः सवर्णः वर्तते, सवर्णसंज्ञकः वर्तते, तस्य सवर्णसंज्ञकस्यापि ग्रहणं करोति। यद्यपि सवर्णसंज्ञा आदौ अस्माभिः ज्ञातव्या वर्तते, ततः परमेव अणुदितसवर्णस्य इति सूत्रस्य स्पष्टता भवितुम् अर्हति। परन्तु तत्र यत्किञ्चित् भवतां पूर्वज्ञानं यदि वर्तते अथवा पूर्वज्ञानं नास्ति यदि तर्हि अपि अत्र सामान्येन श्रुत्वा एषः विषयः सामान्यतया बुद्धौ स्थापयितुं शक्यते। अग्रे ग्रहणकशास्त्रं पठनीयं वर्तते। ग्रहणकशास्त्रं भवति अणुदितसवर्णस्य च प्रत्ययः। तद् ग्रहणकशास्त्रमिति कुतः उच्यते? यतः स्वसवर्णवर्णानां ग्रहणं कारयति तत्, अतः ग्रहणकशास्त्रमिति उच्यते। यथा अ इति वर्णः वर्तते, अ इति ह्रस्वः यदि उच्चारितः तर्हि सः अ इति ह्रस्वः स्वस्य सवर्णवर्णानामपि ग्रहणं कारयति। नाम अ इति उच्चारिते सति तस्य अन्ये ये भेदाः सन्ति, 17 भेदाः, तेषां 17 भेदानाम् अपि ग्रहणं भवति इत्यर्थः। समीचीनं। तर्हि किं कथयति? व्याख्यातुः पङ्क्तिं पश्यन्तु। अणुदितसवर्णस्य चाप्रत्ययः इति अ इ उ इत्यादि संज्ञां वक्ष्यन्। नाम ताः अ इ उ इति तथा द्रष्टुं तु ते वर्णाः वर्तन्ते अ इ उ, परन्तु विशेषेण ताः संज्ञाः कथं सम्पद्यन्ते? अ इति संज्ञा कीदृशी सा संज्ञा सम्पन्ना इति चेत् ग्रहणकशास्त्रत्वम् एतेषां वर्णानां भवति, अथवा एते वर्णाः ग्रहणकवर्णाः अथवा ग्राहकाः वर्णाः सम्पद्यन्ते इति। अतः तेषां ग्रहणविशेषधर्मः एव तत्र कश्चन संज्ञाविशेषः वर्तते। तां संज्ञां वयम् अणुदितसवर्णस्य इति सूत्रपठनसमये स्फुटीकरिष्यामः, पठिष्यामः। अस्तु। ततः परन्तु तदेव कथयन्नस्ति खलु, इत्यादि संज्ञां वक्ष्यन्। नाम अग्रे अ इ उ एतेषां ग्रहणकपरः कश्चन धर्मविशेषः वक्ष्यते, परन्तु सा संज्ञा अ इ उ इति ग्रहणकरूपिणी या संज्ञा वर्तते, सा संज्ञा तावत्पर्यन्तम् अवगन्तुं न शक्या यावत्पर्यन्तं सवर्णत्वं नाम किम् अथवा सवर्णं नाम किम् इति अस्माकं स्पष्टता नास्ति। अतः आदौ किं नाम सवर्णम् इति अयं विषयः अवश्यमेव तत्र अस्माभिः भवति ज्ञातव्यः। समीचीनम्। अस्तु। किं कथयति पश्यन्तु। सूत्रं तुल्यास्य, नाम मूले सूत्रं पठन्तु इत्यर्थः। सूत्रम् एवं वर्तते, तुल्यास्य प्रयत्नं सवर्णम् इति। सूत्रस्य पदच्छेदं पदविभागं यदि पश्यामः तर्हि सूत्रे पदद्वयमेव वर्तते। तुल्यास्य प्रयत्नम् इति एकं पदं वर्तते, सवर्णम् इति द्वितीयं पदं वर्तते। अस्तु। तत्र समासः तुल्यास्य प्रयत्नम् इत्यत्रापि वर्तते, सवर्णम् इत्यत्रापि वर्तते। तत्र प्रधानेन अत्र विचारः यः अस्माभिः अवगन्तव्यः वर्तते, सः तुल्यास्य प्रयत्नम् इत्यत्र कः समासः, कः विग्रहः, कः च अर्थः अस्मात् पदात् उद्भवति इति विषयः अस्माभिः अत्र अस्ति ज्ञातव्यः। तर्हि
तुल्यास्य प्रयत्नम् इत्यस्य विषये अग्रे कथयति। आदौ तत्र तुल्यास्य प्रयत्नम् इत्यस्मिन् पदे आस्य इति यः शब्दः आगतः तस्य शब्दस्य अर्थम् आदौ बोधयन्नस्ति व्याख्याता। किं कथयन्नस्ति सः पश्यन्तु। आस्यं मुखं नाम आस्यम् अर्थात् मुखम् इत्यर्थः। समीचीनं। तत्साम्यस्य सर्ववर्णेषु अविशिष्टत्वात् अव्यावर्तकत्वात् आस्य शब्दः अत्र न मुखमात्रपरः इति मया पङ्क्तिः सामान्येन पठिता। अस्याः पङ्क्तेः अर्थः कः इति सरलीकृत्य वदामि। आदौ तु अस्यां पङ्क्तौ ग्रन्थकारः किं वक्तुम् इच्छति तदादौ वदामि। अत्र इच्छति नाम आस्यम् इत्यस्य मुखम् इति अर्थः भवति खलु। सत्यं भवति, कोशे प्रसिद्धः अयम् अर्थः, परन्तु तावानेव अर्थः अत्र न। आस्य इति शब्दस्य मुखं केवलम् अयमेव अर्थः न। अत्र तु मुखातिरिक्तं विशिष्टं कञ्चन अर्थं वयम् अत्र ज्ञास्यामः अग्रे। आस्यम् अर्थात् मुखम्, आननम् इति वा तस्य नामान्तरं भवति। सः तावानेव अर्थः अत्र न। कुतः न, तत्र कारणं दर्शयति। पश्यन्तु, तत्साम्यस्य नाम कस्य तच्छब्देन तत्र कः ग्राह्यः, किं ग्राह्यं, मुखं ग्राह्यं। पूर्वमुक्तवान् आस्यम् अर्थात् मुखं। तत्साम्यस्य नाम मुखसाम्यस्य, मुखस्य यत् साम्यं वर्तते तस्य सर्ववर्णेषु नाम ये केऽपि सर्वेपि वर्णाः वर्तन्ते नाम सर्ववर्णेषु तत्साम्यस्य, तत्साम्यस्य नाम मुखसाम्यस्य सर्वेषु वर्णेषु अविशिष्टत्वात् नाम सर्वेषामपि वर्णानाम् उच्चारणाय मुखस्य प्रयोगः भवति एव खलु। कः तत्र भेदः, किं तत्र विशिष्टत्वम्। अपि च कथयति अव्यावर्तकत्वात्। व्यावर्तकं भवति निवर्तकं, निवृत्तिं करोति यः, करोति यत् तत् निवर्तकम् अथवा व्यावर्तकम् इति। परन्तु अत्र अव्यावर्तकत्वम् इत्युच्यते। नाम अव्यावर्तकत्वात् नाम मुखं यदि वर्णानाम् उच्चारणस्थानं भवति इति यदि कथयामः तर्हि यद्यपि अत्र आस्य इत्यनेन तत्र मुखगतानि उच्चारणस्थानानि तत्र विवक्षितानि सन्ति, तं विषयं वयम् अग्रे ज्ञास्यामः। तत्र मुखं यदि केवलं सर्वेषां वर्णानाम् उच्चारणस्थानं यदि उच्येत, आस्यम्, आस्यं नाम मुखं यदि उच्येत तर्हि तत्र वर्णेषु उच्चारणस्थानविषये अव्यावर्तकत्वं स्यात्, व्यावर्तकत्वं न स्यात्। नाम अभिप्रायः एषः, नाम सर्वेषाम् अपि वर्णानाम् एकमेव उच्चारणस्थानं स्यात् मुखम्, आस्यं, तावदेव। परन्तु तथा वयं शृणुमः वा? न न न न, वयं तु सूक्ष्मतया अस्य उच्चारणस्थानं कण्ठः, अस्य तालु, अस्य जिह्वा, अस्य दन्ताः, अस्य ओष्ठम्, अस्य नासिका, एवं सूक्ष्मतया अस्माभिः विभागः कृतः वर्तते। परन्तु आस्य शब्दस्य तु मुखम् इत्येव अर्थः। आस्य शब्दात् तत्र भिन्नानि भिन्नानि उच्चारणस्थानानि भवन्ति इति अर्थः कथं लभ्येत इति विषयः, इति विषये अत्र काञ्चित् जिज्ञासां प्रकटयन् अस्ति ग्रन्थकारः। पुनः पश्यन्तु पङ्क्तिं। तत्साम्यस्य नाम मुखसाम्यस्य, पूर्वमुक्तं खलु आस्यं नाम मुखं, सूत्रे आस्य शब्दः प्रयुक्तः वर्तते, तस्य कः अर्थः, मुखम्, एतावानेव अर्थः खलु। तत्साम्यस्य सर्ववर्णेषु नाम सर्वेपि ये वर्णाः वर्तन्ते अविशिष्टत्वात् नाम विशेषः एव न स्यात्, सर्वेषामपि वर्णानाम् एकमेव उच्चारणस्थानं स्यात्, अव्यावर्तकत्वात्
नाम अस्य वर्णस्य इदम् उच्चारणस्थानम्, अस्य वर्णस्य इदम् उच्चारणस्थानम्, एतस्य उच्चारणस्थानं तस्मात् वर्णात् भिन्नं वर्तते, अस्य उच्चारणस्थानं तस्मात् वर्णात् भिन्नं वर्तते इति तत्र मिथः उच्चारणस्थानस्य व्यावर्तकत्वं नाम निवर्तकत्वं न स्यात्। सर्वेषाम् अपि वर्णानां तत्र एकमेव उच्चारणस्थानं स्यात्, तच्च मुखं तावदेव। कथयति अव्यावर्तकत्वात् आस्य शब्दः अत्र न मुखमात्रपरः। यत् अत्र आस्य शब्दः केवलं मुखमात्रपरः नास्ति, तस्य मुखम् एतावदेव अर्थं भवन्तः न अवगच्छन्तु इति एवं कथयन्नस्ति, आदौ एव अलर्ट् कुर्वन् अस्ति। तर्हि जिज्ञासा जायते खलु, यत् मुखम् आस्य इत्यनेन शब्देन तर्हि कः अर्थः ग्राह्यः? आस्यम् अर्थात् मुखं तु एकमेव भवति। तस्मिन् नासिका भवतु वा, तालु भवतु वा, कण्ठः भवतु वा, दन्ताः भवन्तु वा, मूर्धा भवतु वा, जिह्वामूलीयं भवतु वा, न वा? एतान् मेलयित्वा मुखम् इति सिद्धं भवति, परन्तु मुखेन एतेषां पृथक् पृथक् उच्चारणस्थानानां ग्रहणं कथं स्यात्? नाम आस्य इति शब्देन उच्चारिते सति सर्वेषामपि उच्चारणस्थानानां बोधः कथं स्यात् इति अत्र कथयन्नस्ति। नाम अत्र आस्य शब्देन मुखम् इति अर्थं भवन्तः न स्वीकुर्वन्तु। तर्हि कः अर्थः स्वीकर्तव्यः तद् अग्रे कथयति। किन्तु आस्ये अर्थात मुखे भवम् आस्यम् इति। अत्र आस्ये यद् भवम् अर्थात आस्ये अर्थात सप्तमी विभक्तिः अस्ति तत्र, अर्थात मुखे अर्थमपि कृत्वा दर्शयन् अस्ति। आस्ये मुखे कः अभिप्रायः? आस्ये अर्थात मुखे इति अभिप्रायः अस्य। तत्र भवं नाम मुखे आस्ये भवम् आस्यम् इति भवति। तत् किं? ताल्वादिस्थानम्। आस्ये किं भवम्? आस्ये ताल्वादिस्थानं भवम्। अर्थात भवम् अर्थात भवति, यस्य आस्ये मुखे सत्ता भवति। अतः अत्र आस्य शब्देन तालु, कण्ठः, जिह्वा, मूर्धा एतानि उच्चारणस्थानानि ग्राह्यानि इति। तर्हि तत्र मनसि शङ्का जायते, एवम् अर्थः कथं स्वीकृतः? आस्यम् इत्यस्य मुखम् इति अर्थं न स्वीकृत्य आस्ये भवम् इति अर्थः कुतः स्वीकृतः? एतादृश अर्थस्वीकारे तत्र का युक्तिः इत्येतत् सत्यम्। एतादृशी शङ्का जायते, तस्याः अपि समाधानमस्ति, अग्रे एव वदन्नस्ति। तत्र सर्वस्यापि विषयस्य सूक्ष्मतया शास्त्रकारैः व्यवस्था कृता वर्तते। अत्र आस्यम् इत्यस्य अर्थः मुखम् इत्यपि भवति, परन्तु यदा आस्ये भवं नाम आस्ये यद्भवति एतादृशः अर्थः यदा विवक्षितः भवति तर्हि तादृश अर्थे तत्र आस्यम् इत्यपि रूपं भवति इत्यर्थः। तत् कथं भवति? तस्य रूपसिद्धिं दर्शयन् अस्ति प्रमाणपूर्वकम् अग्रे व्याख्याता। पश्यन्तु, तद्धि तस्य एकं सूत्रं भवति, अग्रे पठन् अस्ति। शरीरावयवाद्यत् इति कथयति। इति भवार्थे यत् प्रत्ययः नाम तत्र भवः इति एकः अधिकारः वर्तते तद्धितेषु, तस्मिन् अर्थे अत्र यत् इति प्रत्ययः भवति। कस्मात् शब्दात्? आस्य इति शब्दात्। आस्य इति शब्दः कस्मिन् अर्थे प्रयुज्यते? मुखम् इत्यस्मिन् अर्थे प्रयुज्यते। अतः तस्मात् आस्य इति शब्दात् यत् इति प्रत्ययः भवति। कस्मिन् अर्थे भवति? तत्र भवः इत्यस्मिन् अर्थे भवति। कः अवशेषः तर्हि जायते? आस्य य इति अवशिष्यते वा न वा? आस्य य। तर्हि आस्य य इत्यवस्थायां तत्र अग्रिमा काचित् प्रक्रिया वर्तते।
कथयति, सूत्रं स्मारयति, सूत्रं पठन् अस्ति, यस्येति च, एतत् सूत्रमपि अस्माभिः अग्रे एव पठिष्यते। यस्येति च इति प्रकृत्यन्तस्य, प्रकृत्यन्त्यस्य अकारस्य लोपः। प्रकृतेः अन्त्यः प्रकृत्यन्त्यः, तस्य प्रकृत्यन्त्यस्य। समीचीनं। नाम प्रकृतिः का भवति? प्रकृतिः सा भवति यस्याः प्रत्ययविधानं क्रियते। अत्र कस्मात् शब्दात् अस्माभिः यत् इति तद्धितप्रत्ययः शरीरावयवाद्यत इत्यनेन सूत्रेण कृतः इति चेत् आस्य इति शब्दात् यत् इति प्रत्ययः विहितः। तर्हि आस्य इति यः शब्दः, सः शब्दः प्रकृतिः इत्युच्यते। तस्मात् विहितः यः कश्चन शब्दविशेषः यत् इति सः प्रत्ययः इत्युच्यते। प्रकृतिप्रत्ययानामपि विस्तरेण चर्चा अग्रे भविष्यति। सामान्येन यस्मात् प्रत्ययः भवति तस्य नाम प्रकृतिः इति भवति, अथवा अन्यतपि तस्य एकं नाम वर्तते अङ्गम् इति। अतः तत्सर्वं वयम् अग्रे पठिष्यामः। अस्तु, तदेव कथयन् अस्ति। यस्येति च इति प्रकृत्यन्त्यस्य, नाम आस्य इति या प्रकृतिः वर्तते तस्यां प्रकृतौ यः अन्त्यः वर्तते, अन्ते भवः अन्त्यः, तत्रापि एवमेव यत् प्रत्ययः भवति। अन्त्यस्य अकारस्य, नाम आस्य इत्यत्र यकारोत्तरवर्ती यः अकारः वर्तते तस्य अकारस्य लोपः भवति। आम्, तर्हि का स्थितिः जाता? स्थितिः जाता आस्य या, यकारद्वयं लब्धम् इदानीम्, आस्य या इति लब्धं। समीचीनं। तर्हि अकारस्य लोपः जातः, ततः आस्या इति प्रयोगः तत्र सिद्ध्यति। तत्र पूर्वं यः विद्यमानः अस्ति आस्य इत्यस्य अकारानन्तरम् अवशिष्टः अस्ति यः य-वर्णः, तस्य य-वर्णस्यापि तत्र लोपः भवति। तस्य च यकारस्य लोपः वयम् अग्रे एकं सूत्रं पठिष्यामः, हलोयमाञ्यमिलोपः इत्यनेन भवति। तर्हि किम् अवशिष्यते? आस् या आस्य इत्येव अवशिष्यते। तर्हि पश्यन्तु, आस्य इति शब्दस्य अर्थः मुखं, परन्तु यदा तत्र विशिष्टः कश्चन अर्थः विवक्षितः, तत्र भवः इति, तस्मिंश्च अर्थे यत् इति प्रत्ययः कृतः, तदा अपि तत्र आस्य इत्येव रूपं तत्र सिद्ध्यति। अतः स एव आस्य शब्दः आस्ये भवः इत्यस्मिन् अर्थे सूत्रकारस्य अत्र विवक्षितः वर्तते, तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र। अतः अत्र आस्य शब्दस्य मुखम् इति अर्थः न, परन्तु मुखे भवम्, आस्ये भवम्। आस्ये किं भवति? आस्ये जिह्वा अस्ति, कण्ठः अस्ति, तालुः अस्ति, एते सर्वेपि आस्ये अन्तर्भवन्ति इति कृत्वा आस्य शब्दात् एते सर्वेपि अस्माभिः अत्र अवगन्तव्याः भवन्ति। समीचीनम्। इति एतावता आस्य इति शब्दस्य अर्थः अस्माकं कृते बोधितः व्याख्यात्रा। इदानीं प्रयत्नविषये अग्रे वक्ष्यति। कथयति, प्रकृष्टो यत्नः प्रयत्नः। नाम प्रयत्नः आदौ, नाम प्रयत्नः कः इति आदौ उच्यते। प्रकृष्टः यत्नः प्रयत्नः। प्रकृष्टः नाम प्रकर्षेण कृष्टः अथवा प्रयत्नेन कृतः यत्नः, प्रयत्नः इत्युच्यते। आस्यञ्च प्रयत्नश्च आस्य प्रयत्नौ इति इतरेतरयोगद्वन्द्वसमासः भवति।
अयं सर्वोऽपि यत्नः अस्माभिः किमर्थं क्रियमाणः वर्तते इति चेत् तुल्यास्य प्रयत्नम् इत्यस्य विग्रहः द्रष्टव्यः वर्तते। यथा यावता विग्रहः न अस्माभिः बुद्धिसात् कृतः तावता सूत्रार्थः कथं लब्धः इति स्पष्टता न सुतरां भवति। अतः तर्हि आस्यञ्च प्रयत्नश्च आस्य प्रयत्नम् इति इतरेतरयोगद्वन्द्वसमासः भवति। इतरेतरयोगद्वन्द्वसमासं च वयम् अग्रे पठिष्यामः। समीचीनम्। अग्रे कथयति तुल्यौ आस्य प्रयत्नौ यस्य वर्णजालस्य तत्तुल्यास्य प्रयत्नं परस्परं सवर्णसंज्ञकं भवति, सवर्णसंज्ञकं स्यात् इति भावः। अस्तु, समग्रायाः पङ्क्तेः तु पश्चात् समन्वयनं करिष्यामः। आदौ एतावन्तमेव पङ्क्तेः भागं पश्यन्तु। तुल्यौ आस्य प्रयत्नौ यस्य इति नाम अत्र बहुव्रीहिसमासः वर्तते। क्व तुल्यास्य प्रयत्नम् इत्यत्र नाम तुल्यौ आस्य प्रयत्नौ यस्य, यथा पीतम् अम्बरं यस्य सः पीताम्बरः। अत्र तुल्यौ नाम समानौ, सवर्णौ, सदृशौ इत्यर्थः। तुल्यशब्दः अपि अस्ति खलु तुल्यास्य प्रयत्नम् इत्यत्र, अतः तस्मात् एतादृशः विग्रहः लभ्यते। तुल्यौ आस्य प्रयत्नम्, आस्य इत्यस्य अर्थः अस्माभिः ज्ञातः, उच्चारणस्थानं। प्रयत्नः नाम प्रकृष्टः यत्नः, प्रयत्नः। इतोपि विशेषेण प्रयत्नस्य विषये वयम् अग्रे पठिष्यामः। सद्यः प्रयत्नः कश्चन अस्ति विषयः इति बुद्धौ सामान्येन स्थापयन्तु, तावदेव। वर्णविशेषाणामेव तत्र नाम वर्तते प्रयत्नः इति इत्येव सद्यः बुद्धौ भवतु, अग्रे स्पष्टीभविष्यति। तर्हि तुल्यौ आस्य प्रयत्नौ यस्य वर्णजालस्य। तर्हि अत्र यथा पीतानि अम्बराणि यस्य सः पीताम्बरः, अथवा पीतम् अम्बरं यस्य सः पीताम्बरः इति यथा बहुव्रीहौ अन्यपदार्थः कश्चन भवति, विष्णुः वा अथवा येन पीतानि अम्बराणि धृतानि सन्ति सः कश्चन जनः वा, तर्हि अत्रापि अन्यपदार्थः कः? यदि भवन्तः बहुव्रीहेः किञ्चित् ज्ञानम् आवहन्ति तर्हि अत्र इतोपि एतस्य विचारस्य स्पष्टतायै भवतां साहाय्यं लप्स्यते। नापि लप्स्यते तर्हि पङ्क्तेः समन्वयनेन एव विषयः स्फुटतां यास्यति। तुल्यौ आस्य प्रयत्नौ यस्य नाम यस्य कस्य इति खलु जिज्ञासा जायते। वर्णजालस्य, किञ्चन वर्णजालम् अस्ति तस्य, वर्णजालस्य तत् तुल्यास्य प्रयत्नं भवति। नाम तत् वर्णजालं, वर्णजालं नाम अत्र वर्णजालेन अत्र किं ग्राह्यं नाम वर्णानां समूहः। तद्वर्णजालं तुल्यास्य प्रयत्नं यदि भवति तर्हि तत्परस्परं सवर्णसंज्ञकं स्यात् इति भावः। इति तत्र तुल्यास्य प्रयत्नं सवर्णम् इत्यस्य तत्र सूत्रस्य सरलार्थम् अस्माकं कृते बोधितवान् व्याख्याता। इदानीं मूले स्वयमपि मूले उक्तं सूत्रार्थं प्रति अपि अस्मान् नेष्यति। कः ग्रन्थकारः पश्यन्तु। तदाह ताल्वादि स्थानम् इत्यादिना मिथ इति, अर्थात् एकवारं सूत्रार्थं पठन्तु इति वदन्नस्ति अस्माकं कृते व्याख्याता स्थूलाक्षरैः। तर्हि तत्र किमुक्तं पश्यन्तु। ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इति एतद्द्वयं यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञं स्यात् इति। एतद्विभज्य कथयामि अहं सूत्रार्थं। ताल्वादिस्थानम् इति अर्थः कुतः आगतः? आस्य शब्दादागतः। आभ्यन्तरप्रयत्नश्च इति अर्थः कुतः आगतः? प्रयत्न इति शब्दादागतः। तत्र प्रयत्नस्य भेदद्वयम् अस्ति, तद्भेदद्वयं वयं सर्वमपि अग्रे पठिष्यामः। आभ्यन्तरप्रयत्नश्च इति च इति चेति इति एतत् इति एतत् इत्येतत् नाम
सन्धिशः तत्र पठितम् अस्ति, अहं विभज्य कथयन्नस्मि। इति एतद्द्वयं, किं द्वयम् इति चेत् ताल्वादिस्थानम् इति एकम्, आभ्यन्तरप्रयत्नश्च इति द्वितीयम्। इति एतद्द्वयं यस्य येन तुल्यं, नाम यस्य वर्णस्य येन वर्णेन सह तुल्यं वर्तते तन्मिथः, नाम तन्मिथः, तत् किं तद् वर्णद्विकम् अथवा वर्णद्वयं यद्वर्तते, यस्य मिथः ताल्वादीनाम् अपि च आभ्यन्तरप्रयत्नानां समानता वर्तते, तन्मिथः। मिथः इत्यस्य अर्थं कथयन् अस्ति अधः व्याख्याता, पश्यन्तु। मिथः इति परस्परम् इत्यर्थः। मिथः अर्थात् परस्परं, तन्मिथः सवर्णसंज्ञं स्यात्, नाम तस्य सवर्णसंज्ञा भवति इत्यर्थः। समीचीनम्। अतः एवं रीत्या अत्र अस्माभिः भवति ज्ञातव्यम्। एवञ्च सूत्रार्थः अस्माभिः ज्ञातः। तर्हि आहत्य एकवारम् इतोपि चिन्तनं यदि कुर्मः सरलैः शब्दैः, यद्यपि सरलतया एव सूत्रार्थः लिखितः अस्ति, किमपि नास्ति तत्र, सन्धिपदानि सन्ति तावदेव। अर्थात् सवर्णसंज्ञा, सवर्ण काचित् संज्ञा वर्तते, सा संज्ञा तेषु वर्णेषु भवति अथवा तेषां वर्णानां परस्परं भवति, येषां वर्णानाम् उच्चारणस्थानानि अपि च प्रयत्नाः, आभ्यन्तरप्रयत्नाः ये भवन्ति तेषां समानता भवति, तुल्यता भवति। उक्तं खलु तुल्यास्य प्रयत्नम् इति। तुल्यता यदि भवति तर्हि ते सवर्णसंज्ञकाः परस्परम् उच्यन्ते इति। तर्हि इदानीम् अग्रे एते वर्णाः, एतेषां वर्णानां सवर्णसंज्ञकाः वर्तन्ते। सवर्णं नाम तत्र समानः वर्णः येषां, ते सवर्णाः। अत्र वर्णशब्दः अक्षरपर्यायः न, परन्तु वर्णेषु विद्यमानः कश्चन धर्मविशेषः, उच्चारणस्थानपरकः धर्मविशेषः वा अथवा आभ्यन्तर प्रयत्नपरकः धर्मविशेषः वा। अपि च काचित् संज्ञा वर्तते, सवर्णसंज्ञा, अन्वर्थसंज्ञा एव वर्तते। समानः वर्णः सवर्णः अथवा सवर्णम् इति तत्र वक्तुं शक्नुमः। आम्, तर्हि अथवा समानः वर्णः येषाम् अथवा यस्य वर्णजालस्य तत् सवर्णम् इत्युच्यते इति वा सवर्णम् इत्यस्य विग्रहः अस्माभिः कर्तुं शक्यते। अस्तु, एवं तर्हि तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन अस्माभिः अयम् अर्थः ज्ञातः। इदानीम् इतोपि सवर्णं नाम के वर्णाः सवर्णसंज्ञकाः भवन्ति इति एतद् इतोपि अस्माभिः न ज्ञातं वर्तते। कुतः न ज्ञातं वर्तते इति चेत् यतः एतावता वयं कस्य वर्णस्य किम् उच्चारणस्थानं भवति इत्येव न जानीमः। न, वयं स्वपूर्वज्ञानबलात् जानीमः, परन्तु ग्रन्थक्रमेण तु न ज्ञातवन्तः स्मः वयम् एतावता कस्य वर्णस्य किम् उच्चारणस्थानं वर्तते, अपि च कस्य वर्णस्य कः आभ्यन्तरप्रयत्नः वर्तते इत्यपि न वयं जानीमः एतावता सामान्येन वर्णान् जानीमः वयम् इत्येव चिन्तनीयम्। उच्चारणस्थानानि अपि च कस्य कस्य वर्णस्य किं किम् उच्चारणस्थानं वर्तते इति ज्ञानं यदा भविष्यति, अपि च कस्य कस्य वर्णस्य कः कः आभ्यन्तरप्रयत्नः वर्तते इति च यदा ज्ञानं भविष्यति, ततः परमेव खलु वयम् एतं निर्णयं कर्तुं शक्नुमः। आम्, एते वर्णाः दृश्यन्ते अत्र, एतेषां परस्परम् उच्चारणस्थानस्यापि समानता वर्तते, अपि च तत्र आभ्यन्तरप्रयत्नानामपि समानता वर्तते, अतः एतेषां परस्परं सवर्णसंज्ञा वर्तते।
सवर्णसंज्ञायाः प्रयोजनं तु अग्रे ज्ञास्यते। शास्त्रप्रक्रियायाः यदा आरम्भः भविष्यति, अकस्सवर्णे दीर्घः इत्यादिभिः सूत्रैः यदा अस्माभिः सन्धिकार्याणि करिष्यन्ते, अथवा इतोपि सैद्धान्तिकानां विचाराणां तत्र अस्माभिः यदा चर्चा करिष्यते, तदा तत्र विषयः सवर्णसंज्ञायाः प्रयोजनपरकः विषयः स्पष्टः भविष्यति। सद्यः तु सवर्णसंज्ञा केषां कथञ्च सम्भवति इत्येव सद्यः अस्माभिः सम्यक्तया ज्ञातव्यं वर्तते। समीचीनम्। एवं तर्हि प्रकृते तत्र आदौ जानीयाम वयं यत् केषां वर्णानाम् उच्चारणस्थानं किं किं वर्तते, आभ्यन्तरप्रयत्नश्च कः कः वर्तते। तत्तु तुल्यास्य प्रयत्नं सवर्णमित्यनेन नोच्यते यत् कस्य कस्य वर्णस्य उच्चारणस्थानं किं किं वर्तते। अपि च न च अष्टाध्याय्यां क्वापि उक्तं सूत्रकारेण यत् कस्य स्थानस्य उच्चारणस्थानं किं किं वर्तते इति। अतः अग्रे कथयति, व्याख्यातारं पश्यन्तु। कस्य किं स्थानम् इत्याकाङ्क्षायां तद्व्यवस्थापकानि पाणिन्यादिशिक्षावचनानि अर्थतः सङ्गृह्णाति। सूत्रकारेण शिक्षाग्रन्थः प्रथमतया रचितः इत्यपि विदुषां किञ्चन मतं। शिक्षाम् आदौ उक्त्वा वर्णान् आदौ बोधयित्वा ततः परं शब्दानुशासनस्य उपदेशं कृतवान्। अतः अधुना अत्र अग्रे यानि वाक्यानि कौमुद्याम् उच्यमानानि सन्ति तानि वाक्यानि तत्र कथयति। पश्यन्तु व्याख्याता, कस्य किं स्थानमिति आकाङ्क्षायां तद्व्यवस्थापकानि, नाम किं स्थानं कस्य वर्तते इत्यस्य व्यवस्थापकानि पाणिन्यादिशिक्षावचनानि। आदिशब्देन तत्र अन्येषामपि आचार्याणाम् अथवा शिक्षाकृतां ग्रहणम् अस्माभिः कर्तुं शक्यते। यतः वर्णानां विषये या शिक्षा प्रदत्ता वर्तते सा शिक्षा केवला आचार्येण एव प्रदत्ता वर्तते इति नास्ति। अनेकः शिक्षाग्रन्थः तत्र वर्तते। अनेकस्य शिक्षाग्रन्थस्य तत्र सङ्कलनम् अभिप्रायञ्च आदाय अत्र अग्रे वर्णानाम् उच्चारणव्यवस्थां कथयन्नस्ति इति व्याख्याता कथयति आदिशब्दग्रहणद्वारा। यद्यपि वर्णानाम् उच्चारणविषयः तु सर्वोऽपि विषयः पाणिनीयशिक्षायाम् अन्तर्भवत्येव। अपि च पाणिनीयशिक्षा अपि अद्यत्वे द्विधा लभ्यते। एका पाणिनीयशिक्षा तु श्लोकात्मिका वर्तते, येन अक्षरसमाम्नाय अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इत्यादयः श्लोकाः तत्र वर्तन्ते। नाम एषा शिक्षा पाणिनेः केनचन शिष्येण रचिता, पाणिनेः सिद्धान्ताः तत्र निवेशिताः इति केचन वदन्ति। परन्तु केचन तु तथा मन्वते यत् पाणिनीयशिक्षा तावत् तत्र पाणिनेः सर्वमपि वचनं व्याकरणसम्बद्धं तावत् श्लोकपरं नास्ति, सूत्रपरमेव अस्ति। अतः तत्र सूत्रकारेण शिक्षा अपि सूत्रवचनैरेव लिखिता वर्तते। अतः सूत्रात्मिका शिक्षा अपि अस्ति, अधुनापि अस्ति। मम सविधे अपि अस्ति, मम सङ्गणके अपि अस्ति, पुस्तकरूपेण अपि अस्ति। सूत्रात्मिका शिक्षा इदं प्राथम्येन यदि केनापि महता प्रयत्नेन प्राकाश्यम् आनीता तत्र अस्मिन् नाम प्रायः एवं कथयामि चेत् अस्मिन् आधुनिके काले, तर्हि तस्य श्रेयः अथवा तस्य तत्र क्रेडिट् यद्भवति तद् स्वामी दयानन्दसरस्वतीमहोदयस्य कृते गच्छति। सः इदं प्रथमतया तत्र उत्तरभारते कस्यचित् ब्राह्मणस्य गृहे अतीव प्राचीनां लिपिं, तत्र अतीव जीर्णशीर्णावस्थायां प्राप्तां लिपिं स्वीकृत्य पाणिनीयशिक्षायाः तां लिपिं स्वीकृत्य तस्याः प्रकाशनं कृतवान्।
अतः तां सूत्रात्मिकां पाणिनीयशिक्षां सः उज्जीवितवान्। अतः सूत्रात्मिका अपि पाणिनीयशिक्षा तत्र लभ्यते। श्लोकात्मिका पाणिनीयशिष्येण रचिता पश्चात् इति केचन तथा कथयन्ति, परन्तु सर्वेपि एतत् कथनं पूर्णतया नाङ्गीकुर्वन्ति इत्यत्र अस्ति मतभेदः अपि। भवतु नाम। तर्हि किं कथयति? पाणिन्यादिशिक्षावचनानि अर्थतः सङ्गृह्णाति। नाम तेषां शिक्षावचनानां यः अर्थः वर्तते तम् अर्थम् आदाय अत्र स्वीयैः वचोभिः तम् अर्थम् अत्र अग्रिमेषु वाक्येषु निवेशयति इत्यर्थः। तेषां सङ्ग्रहणं करोति इत्यर्थः। किं कथयति? अकुहेत्यादिना मूले उक्तं खलु, किमुक्तम्? अकुहविसर्जनीयानां कण्ठः इति। अतः तत्र पश्यामः किं कथयति अग्रे। अ इति अष्टादशभेदाः गृह्यन्ते। नाम अकुह इत्यत्र अ इति वर्णः यः आदौ पठितः, तस्मात् सः केवलः ह्रस्वः अ इत्येव न, परन्तु तस्य अष्टादशभेदानां ग्रहणं भवति प्रत्याहारसूत्रेषु। अय्युण् इति यत्र पठितं वर्तते तत्र अ इत्यनेन तस्य अष्टादशभेदाः ये अस्माभिः गतपाठे एव पठिताः तेषामपि यत्र ग्रहणं भवति इति। तद्ग्रहणमेव तत्र केन ग्रहणकशास्त्रेण भवति, यदस्माभिः अणुदित्सवर्णस्य च प्रत्ययः इति रूपेण अग्रे पठिष्यते। समीचीनम्। अतः एवम् उक्तवान्। अग्रे किं कथयति? कु इति कादिपञ्चात्मकः कवर्गः इति कथयति। नाम कु इत्यनेन किं ग्राह्यं? कु अर्थात् कवर्गः इति। कादिपञ्चात्मकः नाम क आदौ येषां ते कादयः, क ख ग घ ङ एते पञ्चवर्णाः कु इत्यनेन अत्र ज्ञातव्याः। क्व? अकुह इत्यत्र अकुह विसर्जनीयानां कण्ठः इत्यस्मिन् वाक्ये। एवं खलु? तर्हि कु इति कादिपञ्चात्मकः कवर्गः वर्तते इति। समीचीनं। तर्हि अग्रे कथयन् अस्ति किञ्चित्। न च अणुदित्सूत्रस्य इदानीम् अप्रवृत्तेः कथम् अत्र अ इति अष्टादशभेदानां ग्रहणमिति वाच्यम्। समीचीनम्। अत्र कश्चन विषयः उच्यमानः वर्तते। अस्मिन् विषये च किञ्चित् मया पूर्वमपि उक्तं। नाम प्रत्याहारसूत्रेषु अ यु ऋ इत्यादयः ये सन्ति वर्णाः, तेषां वर्णानां विषये नाम तत्र विद्यमानः यः अकारः इकारः उकारः च सः स्वस्य अष्टादशभेदानामपि ग्रहणं करोति। अय्युण् इत्यस्मिन् सूत्रे अ इति यः वर्णः अस्ति सः केवलः ह्रस्वः अ इत्येव वर्णाः न, अपि तु तस्य सर्वेपि अष्टादशभेदाः तेन अ इति वर्णेन अस्माभिः ज्ञातव्याः। तद् कथं? ग्रहणकशास्त्रबलात् भवति। ग्रहणकशास्त्रं किम्? अणुदित्सवर्णस्य च प्रत्ययः इति अग्रे अस्माभिः पठिष्यते। ग्रहणकशास्त्रबलादेव इदं सम्भवति इति। समीचीनं। तर्हि अत्र कथयन् अस्ति, नाम अत्र शङ्का उत्पाद्यमाना वर्तते, तथा शङ्का न कर्तव्या इति व्याख्याता कथयन् अस्ति। किं कथयन् अस्ति? अणुदित्सूत्रस्य इदानीम् अप्रवृत्तेः, नाम अणुदित्सूत्रस्य अधुना प्रवृत्तिः न भवति इति कृत्वा कथमत्र अ इति अष्टादशभेदानां ग्रहणं? नाम पूर्वं यदुक्तं खलु अ इति अष्टादशभेदाः गृह्यन्ते, अधुनैव उक्तं। गृह्येरन्नपि कुतः न गृह्येरन्? यदि
अयुण् इत्यादिषु विद्यमानेन अकारेण तस्य सर्वेपि अन्ये ये 17 भेदाः वर्तन्ते तेषां यदि ग्रहणं न स्यात् तर्हि नाम तमपि योजयित्वा आहत्य 18 भवन्ति। तेषाम् 18 भेदानां यदि ग्रहणं न स्यात् तर्हि तु तत्र दृश्यमानस्य एव अ इत्यस्य एव उच्चारणस्थानं कण्ठः इति भविष्यति। दीर्घस्य षड्भेदाः, प्लुतस्य च षड्भेदाः ये सन्ति, अथवा ते ये भेदाः अस्माभिः आहत्य 18 भेदाः पठिताः सन्ति, तर्हि तेषाम् उच्चारणस्थानं किं भविष्यति इति खलु जायते जिज्ञासा। तेषाम् उच्चारणस्थानस्य तर्हि स्पष्टता न स्यात् इति चेत् अत्र अ इत्यनेन सर्वेपि 18 भेदाः गृह्यन्ते इति मन्तव्यम् इत्यर्थः। परन्तु तत्र नाम अधुना अस्माभिः अणुदितसवर्णस्य चा प्रत्ययः इति सूत्रं न पठितं, तत्तु अग्रे पठिष्यते। अपि च यदि शिक्षाग्रन्थः आदौ रचितः, अष्टाध्यायी पश्चात् रचिता इत्यपि यदि मतम् अस्ति केषाञ्चन, तर्हि अपि शिक्षाग्रन्थरचनवेलायां तु अणुदितसवर्णस्य इति सूत्रं नासीत्, यतः इदं तु अष्टाध्यायीस्थं सूत्रं। तर्हि शिक्षायां पठिता एषा व्यवस्था, तस्यां व्यवस्थायाम् अणुदितसवर्णस्य च प्रत्ययः इति अस्य सूत्रस्य नाम ग्रहणकशास्त्रस्य प्रवृत्तिः कथं स्यात्? न स्यात् खलु। यदि न स्यात् तर्हि तत्र अ इति 18 भेदानां ग्रहणं न सम्भवेत् इति तत्र शङ्का क्रियमाणा वर्तते पूर्वपक्षिणा। इति न च वक्तव्यम् इति तस्य कृते कथयन्नस्ति अत्र व्याख्याता। नाम न च अणुदितसूत्रस्य इदानीम् अप्रवृत्तेः, नाम तस्य अधुना प्रवृत्तिः नास्ति, तत्तु सूत्रम् अग्रे पठिष्यते। अष्टाध्यायीग्रन्थः यदा रचयिष्यते तस्मिन् ग्रन्थे अणुदितसूत्रं यदा पठिष्यते ततः परमेव तस्य प्रवृत्तिः वक्तुं शक्यते। शिक्षाग्रन्थवेलायां तु अथवा शिक्षापठनसमये तु तस्य प्रवृत्तिः नास्ति खलु। अतः तस्य अत्र प्रवृत्तिः नास्ति इति कृत्वा तत्र अ इत्यस्य सर्वेषामपि उच्चारणस्थानानां तर्हि तत्र कण्ठः इति उच्चारणस्थानं न स्यात्। सर्वेषामपि भेदानाम् अ इत्यस्य सर्वेषामपि भेदानां कण्ठः इति उच्चारणस्थानं न स्यात्, परन्तु अपेक्षितं तु तेषामपि उच्चारणस्थानं कण्ठः इत्येव। अथ एवं न शङ्कनीयं, कुतः अग्रे कथयति, लौकिकप्रसिद्धिम् आश्रित्य एव एतत् प्रवृत्तेः इति। लौकिकी एषा प्रसिद्धिः वर्तते। अङ्गीकुर्मः अधुना यत्सूत्रद्वारा तत्तद्वर्णस्य सर्वे सवर्णाः गृहीताः भवन्ति, एवमेव अस्य अकारस्यापि अस्य सवर्णवर्णाः ये वर्तन्ते 18 भेदाः सर्वेपि ते गृहीताः भवन्ति। तत्सूत्रम् अत्र न प्रवर्तते, अथवा तस्मात् सूत्रात् पूर्वमेव इमानि शिक्षावचनानि उक्तानि सन्ति इति यदि अस्ति इति सत्यम् अङ्गीकुर्मः, तादृशी स्थितिः अस्ति। परन्तु तथापि अत्र अ इत्यनेन तत्र 18 ग्रहणम् अस्माभिः तस्य सूत्रस्य अप्रवृत्त्या अपि अत्र अवगन्तव्यम्। कुतः? लौकिकप्रसिद्धिम् आश्रित्य एव एतत् प्रवृत्तेः। नाम वस्तुतः तत्र लौकिकीं प्रसिद्धिम् आश्रित्य, लौकिक्याः प्रसिद्ध्याः आश्रयणं स्वीकृत्य एव अत्र नाम अणुदितसवर्णस्य इत्यस्य प्रवृत्तिः भवति इत्येव मन्तव्यं। कुतः? यतः लोके अकारस्य सर्वेषाम् अपि, लोके नाम संस्कृतलोके इति व्यवहर्तव्यं वयं। लोकेन संस्कृतव्याकरणपठनसमये लोकेन संस्कृतलोकस्य एव ग्रहणं व्याकरणनियमेषु कुर्याम, संस्कृतेतरलोकः न। अतः नाम संस्कृतलोके एतेषां सर्वेषामपि 18 भेदानामपि अकारादीनां तत्र कण्ठः इत्येव उच्चारणस्थानम् उच्यते, अन्यद् उच्चारणस्थानं तेषां नास्ति इति कृत्वा तत्र लौकिकीं प्रसिद्धिम् आश्रित्य एव, नाम लोके प्रसिद्धिः का वर्तते, नाम एतेषां कण्ठतः एव उच्चारणस्य प्रसिद्धिः या वर्तते, तां प्रसिद्धिम् आश्रित्य एव अत्र
एतत् प्रवृत्तेः नाम अस्य प्रवृत्तिः भवति कस्य अणुदित् सवर्णस्य च प्रत्ययः इत्यस्य शास्त्रस्य प्रवृत्तिः अत्र भवति इत्यर्थः इति कथयन् अस्ति। समीचीनम्। अग्रे कथयति एवम् अग्रेपि कथञ्चित् समाधानं बोध्यम्। अग्रे उत्तरोत्तरमपि एवम् अत्र समाधानम् अस्माभिः अवगन्तव्यं भवति इत्यर्थः। नाम अग्रे यानि सूत्राणि आगमिष्यन्ति इचु येषानां तालु इत्यादिषु अपि ते ते वर्णाः स्वसवर्णस्य अत्र ग्राहकाः भवन्ति। तत्र लोके तथा व्यवहारात् एव तत्र अणुदित्सवर्णस्य सूत्रस्य प्रवृत्तिः तत्र भवति। अतः आम् अणुदित्सवर्णस्य इति सूत्रं तु सूक्ष्मतया अग्रे पठनीयमस्ति इति मया पूर्वमेव उक्तं वर्तते, परन्तु सामान्येन एषः विषयः तु भवद्भिः ज्ञातः एव यत् तस्य सः वर्णः स्वसवर्णवर्णान् गृहीतुं शक्नोति, नाम तेषामपि ग्रहणं कारयितुं शक्नोति इत्यत्र कारणं भवति अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रम्। समीचीनं। तर्हि एतावद् उक्त्वा एवम् अग्रेपि कथञ्चित् समाधानं बोध्यमिति उक्त्वा ततः परम् इदानीं शास्त्रीयं विग्रहं प्रदर्शयति अस्य शिक्षासूत्रस्य कस्य अकुहविसर्जनीयानां कण्ठः इत्यस्य। पश्यन्तु कथम्। अश्च कुश्च हश्च विसर्जनीयश्च इति विग्रहः इति कथयन् अस्ति। अत्र कः समासः? इतरेतरयोगद्वन्द्वः। यश्च समासप्रकरणे अस्माभिः पठिष्यते इति उक्तमेव। अतः इतरेतरयोगद्वन्द्वे यदा एतेषाम् अत्र समासः क्रियते तदा आहत्य प्रयोगः भवति अकुहविसर्जनीयाः इति। यथा रामश्च श्यामश्च घनश्यामश्च रामश्यामघनश्यामाः तद्वदत्रापि अश्च कुश्च हश्च विसर्जनीयश्च अकुहविसर्जनीयाः तेषाम् अकुहविसर्जनीयानाम् इति मूले उक्तं खलु तद्वत्। अग्रे कथयति विसर्जनीयशब्दः अपि विसर्गपर्यायः। नाम प्रकृते विसर्जनीय इति यः शब्दः प्रयुक्तः सः विसर्गपर्यायः एव वर्तते। तस्य अन्यम् अर्थम् आवगच्छन्तु विसर्ग इति शब्दस्य एव सः पर्यायशब्दः भवति अथवा विसर्ग इत्यस्यैव नामान्तरं भवति विसर्जनीयः इति। समीचीनं। तर्हि एतेषाम् उच्चारणस्थानं किं? कण्ठः। कण्ठः एतेषाम् उच्चारणस्थानं भवति। अस्माकं शरीरे कण्ठः क्व वर्तते अथवा अ इति उच्चारयामः यदा तदा ध्वनिः कुतः आगच्छन् वर्तते, कस्य मुखावयवस्य प्रयोगः जायमानः वर्तते इति उच्चारणसमये एव वयं तत्र अनुभवं कर्तुं शक्नुमः। समीचीनम्। अग्रे कथयति इचुयशेति। अग्रिमं शिक्षासूत्रम् अर्थतः सङ्कलय्य पठितं खलु दीक्षितेन। किम्? इचुयशानां तालु इति। तस्य विषये अग्रे इदानीं कथयति। किं कथयति? इ इति 18 भेदाः। अत्रापि तद्वदेव, नाम अणुदित्सवर्णस्य अत्र वृत्तिः अवगन्तव्या। यद्यपि तत्सूत्रम् अग्रे पठिष्यते तथापि कुतः लोके तथा एतेषां सर्वेषामपि भेदानां संस्कृतलोके एतेषां भेदानां तालु परतया उच्चारणत्वात्। अस्तु। इ इति 18 भेदाः। अत्रापि यथा इ अ इत्यस्य 18 भेदाः अस्माभिः गृह्यन्ते स्म, एवमेव इ इत्यस्यापि 18 भेदाः अत्र गृह्यन्ते। तेषां सर्वेषामपि उच्चारणस्थानं तालु भवति। अग्रे चु इति चवर्गः। कुचुटुतुपु एते सर्वेपि भवद्भिः श्रुताः एव स्युः। तेपि स्वसवर्णानां ग्रहणं कुर्वन्ति। यथा कु इत्यनेन क ख ग घ ङ एते पञ्च अपि गृहीताः। तस्यापि अणुदित्सवर्णस्य इत्यनेनैव ग्रहणं भवति। तदपि अग्रे पठिष्यति। यः कोऽपि वर्णः सवर्णिनं गृह्णाति चेत् तत्र कारणम् अणुदित्सूत्रमेव व्याकरणशास्त्रे। अस्तु। तर्हि चु इति चवर्गः।
अग्रे इदानीं विग्रहं दर्शयति। इश्च चुश्च यश्च शश्चेति विग्रहः इति। इश्च चुश्च यश्च शश्च इचुयशाः इतरेतरयोगद्वन्द्वः अस्ति अत्रापि। तेषाम् इचुयशानां ततः अग्रे उक्तवान् तालु नाम तालु इति उच्चारणस्थानं भवति इत्यर्थः। किं नाम तालु इति कथयति। काकुदं काकुदम् इति नामान्तरं भवति तालु इत्यस्य। काकुदम् इति श्रुत्वापि नावगम्यते यत् तालु किम् अस्ति तर्हि च इति उच्चारणं कुर्वन्तु। च जिह्वायाः यत्र स्पर्शः जायते तत् तालु च तस्य एव च नामान्तरं काकुदम् इति भवति। अतः भवतां स्वयमेव अनुभवः वर्णानाम् उच्चारणं स्वयमेव भवतां कृते अनुभवं कारयिष्यति यद् मम उच्चारणस्थानम् इदं वर्तते, नाम अस्य उच्चारणस्थानस्य नाम एतद् वर्तते इति। समीचीनम्। अग्रे कथयति ऋटुरषेति अर्थात् मूले पश्यन्तु इति। मूले किमुक्तं ऋटुरषाणां मूर्धा इत्युक्तम्। तत्रापि कथयति ऋ इति 18 भेदाः पूर्वं पठितम् अस्माभिः गतपाठे खलु। अ इ उ ऋ येषां वर्णानां प्रत्येकम् 18 भेदाः। अतः ऋवर्णेन अपि अत्र तस्य 18 भेदानां ग्रहणं भवति इति। अतः तेषां सर्वेषामपि उच्चारणस्थानं मूर्धा इति भवति। ऋटुरषाणां मूर्धा इत्युक्तं खलु अतः। अग्रे कथयति टु इति टवर्गः। टु इत्यनेन कः ग्राह्यः टवर्गः ग्राह्यः टठडढण इति। इदानीं विग्रहं प्रदर्शयति। आच टुश्च रश्च शश्च इति विग्रहः। आ इति किम् आ इति अर्थात् ऋ इति। ऋ इत्यस्य वर्णस्य ऋ इति मया मिश्रितम् उच्चारणं क्रियमाणम् अस्ति। उत्तरभारते अस्य उच्चारणं रि इति भवति, दक्षिणे तावत् ऋ इति भवति। दक्षिणे अपि प्रान्तान्तरं गच्छामः आन्ध्रादिषु कदाचित् तत्र ऋ इत्येव श्रूयते, उत्कलादिषु तु सर्वथा ऋ इत्येव श्रूयते। अतः प्रान्तभेदकारणात् तथा उच्चारणभेदः दृश्यते। सः विषयः अस्माकम् अत्र न मुख्यः। अतः भवतां यथा बोधः जायमानः अस्ति तथा बोधं भवन्तः अत्र कुर्वन्तु। अस्तु, तर्हि ऋ अर्थात् आ इति। कुतः? यतः ऋ इति शब्दस्य प्रथमाविभक्तेः एकवचने आ इति रूपं भवति। समीचीनं। यथा मातृ इत्यस्य माता, पितृ इत्यस्य पिता, एवं रीत्या भवति खलु। तद्वद् अत्रापि ऋ इत्यस्य आ इति प्रयोगः भवति। एवं खलु। अतः आ च टुश्च रश्च शश्चेति विग्रहः आहत्य नाम पदं कथमुच्यते ऋटुरषाः तेषां ऋटुरषाणाम् एवं रीत्या उच्यते। अत्रापि इतरेतरयोगद्वन्द्वसमासः वर्तते। एतेषाम् उच्चारणस्थानं किमस्ति तदुक्तं मूले मूर्धा इति कथयति। अग्रे कथयति, तमेव विषयं कथयन्नस्ति आ इति विषये। ऋशब्दस्य आ इति प्रथमा एकवचनान्तं धाता इति वत्। ऋशब्दस्य प्रथमाविभक्तेः एकवचने पुंलिङ्गे आ इति प्रयोगः भवति इति। स्त्रीलिङ्गे तु किं स्यात् री इति स्यात्, परन्तु वर्णः पुल्लिङ्गे एव व्यवह्रियते आधिक्येन इति कृत्वा अत्र आ इति पुल्लिङ्गे व्यवहृतं। समीचीनम्। अतः यथा धाता भवति धातृ इति ऋकारान्तस्य तद्वद् ऋ शब्दस्य आ इति प्रयोगः भवति। अयं विषयः स्पष्टः। अस्तु, अग्रिमं शिक्षासूत्रम् अर्थतः लिखितं किं लृतुलसेति। मूले पश्यन्तु। लृतुलसानां दन्ताः इति। अत्र कथयति
लृ इति 12 भेदाः, नाम लृ इत्यस्य 12 एव भेदाः भवन्ति। कुतः? अस्माभिः पूर्वमेव पठितमासीत् किल, यत् अस्य तत्र दीर्घः न भवति। अतः दीर्घाभावात् साक्षात् अनुनासिकपक्षे निरनुनासिकपक्षे च षड्भेदाः अत्र न्यूनाः भवन्ति इति। अग्रे किं कथयति? तु इति तवर्गः तथा दधना इत्यर्थः। आ च न आ इत्येव अत्र लृशब्दस्यापि आ इत्येव भवति, अग्रे वदिष्यति। आ च तुश्च लश्च सश्चेति इति विग्रहः। तर्हि लृतुलसानाम् इति तत्र भवति किञ्चन पदं निर्मितम्। अग्रे कथयति लृ शब्दस्यापि आ इत्येव प्रथमा एकवचनान्तम् इति। लृ शब्दस्यापि प्रथमविभक्तेः एकवचने आ इत्येव भवति, ला इति न भवति। कुतः न भवति तद् अग्रे ज्ञास्यते, यदा वयं ऋ अपि च लृ अनयोः सवर्णसंज्ञां पठिष्यामः। समीचीनम्। अग्रे किं कथयति तत् पश्यन्तु। आ औ आ अलौ अलः नाम एवं रीत्या रूपाणि भवन्ति। कस्य? लृ इत्यस्य वर्णस्य। ऋ वर्णस्य तु आ अरौ अरः एवं रूपाणि भवन्ति, परन्तु लृ इत्यस्य स्वरस्य तु आ अलौ अलः इत्येवं रीत्या रूपाणि भवन्ति इति। समीचीनम्। अत्र लृ वर्णस्य विषये किञ्चित् विशेषेण वक्तव्यम् अस्ति। अस्य उच्चारणविषये किञ्चित् मया वक्तव्यम् अस्ति। तस्य विषयः किञ्चित् विशेषेण वक्तव्यः इति कृत्वा तत्र समयः अपेक्षितः। तं विषयम् अहम् अग्रिमे पाठे वदिष्यामि। लृ वर्णस्य तत्र उच्चारणपरिष्कारसम्बन्धे किञ्चित् तत्र विषयः चर्चनीयः अस्ति। अतः अद्य वयम् एतावदेव पठामः। एतावदेव पठित्वा अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः इति। एवञ्च 17 पाठः संज्ञाप्रकरणस्य अस्य समाप्तिं गतः। सर्वेभ्यः श्रोतृभ्यः नमः।